नारायणा अखिलगुरो भगवन्नमस्ते नारायणीयम् दशकम् नाल्पति अञ्च बाललीलकै सबलमुरारे पाणिजानुप्रचारैः किमपि भवनभागान् भूषयन्तौ भवन्तौ लित चरण कञ्जौ मञ्जुमञ्जीर सिञ्जा श्रवणकुदुग बाजौ चेरदुच्चारुवेगाद् मृदु मृदु विकसन्दौ उन्मिषन्दौ वदन्तौ वदन पदिद केशौ दृश्यपादाब्ज देशौ करान्द व्यालगत्कङ्गणाङ्गौ मदिमहरदमुच्चैः पश्यताम् विश्वनृणाम् अनुसरदि जनौखे कौदुगौ व्याकुलाक्षे किमपि कृत निनादम् द्रवन्दौ पृष्ठदो दत्तदृष्टि किमिव न वि कौतुकम् वासुदेव हृदगदिषु पदन्तौ उत्तिदौ लिप्तपङ्गौ दिवि मुनिबिरपङ्गैः सस्मिदम् वन्द्यमानौ कृतमदजननीभ्याम् सानुकम्बम् गृहीतौ मुहुरपि परिरब्दौ द्राह्युवाम् चुम्बितौ च स्नुदकुजबरमङ्गे दारयन्ती भवन्दम् तरलमदीयशोदा स्तन्यदादन्यधन्या कपडपशुभमध्ये मुग्धहासाङ्गुरन्ते दशनमुगुळहृद्यम् वीक्ष्यवक्त्रम् जहर्ष तदनुचरणचारी तारकैः सागमाराद् निलयतति खेलन् बालचापल्यशाली भवनशुकविलालन् वल्सखाञ्चानुदावन् कदमविहृदहासैः गोपकैर्बारितोऽबू हलदरसकितस्त्वम् यत्र यत्रोपयादक विवशपदिदनेत्राः तत्र तत्रैव गोप्यः विगलितगृहकृत्याः विस्मृतापत्यवृत्याः मुरहर मुहुरत्यन्दाकुला नित्यमासन् प्रतिनवनवनीदम् गोपिका दत्तमिच्छन् कलपदमुपकायन् कोमलम् क्वाभि नृत्यन् सदयुवतिलोकैः अर्पितम् सर्पिरम् सन् क्वचन नवविपक्वम् दुग्धमप्याप्बस्तम् मम बलिगेहे याचनाम् जातमास्ताम् इह पुनरबलानाम् अग्रदो नैव कुर्वे इति विहितमधिक्यम् देवसन्दिज्ञयाज्ञाम् दधिघृतमहरस्त्वम् चारुणा चोरणेन तव दधिकृतमोषे गोषयोषो जनानाम् अभजदहृदिरोषो नावकाशम् न शोगः हृदयमभिमुषित्वा हर्षसिन्धौन्यदास्त्वम् स मम शमयरोगान् वादगेहादिनाथ नारायणा अखिलगुरो गुरो भगवन् नमस्ते सर्वत्र गोविन्दनामसङ्कीर्तनम् गोविन्द नारायणा नारायणाखिल गुरो भगवन्नमस्ते हरे कृष्णा गुरुवायुरप्प नारायण नारायण नारायण